रुद्राय च नमः साम्राय चारुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो अन्ध्रे च हनीयसे च नमो वृक्षेभ्यो हरिवेशेभ्यो नमस्काराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः कीर्त्याय च कूर्याय च नमः भार्याय च भार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आधार्याय चालाद्याय च नमः शिष्याय च धेन्याय च नमः शिखर्याय च प्रवाह्याय च रमयिण्याय च प्रबध्याय च नमः कृगंशिलाय च क्षयणाय च नमः प्रवर्धिने च पुलस्तये च नमो गोष्ठ्याय च गुह्याय च नमः शल्याय च गेह्याय च नमः कात्याय च गह्वरेष्ठाय च नमो आतुल्याय च विभेष्ट्याय च नमः पागन्धव्याय च लजस्याय च नमः शुष्ट्याय च हरित्याय च नमो लोप्याय च लभ्याय च नमः ऊर्याय च धूर्याय च नमः पन्याय च वन्नसज्जाय च नमो मकरमाणाय चाभिघ्नये च नमः